93rd दशकं बन्धुस्नेहं विजह्यां तव हि करुणया त्वयि उपावेशित आत्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगत् वीक्ष्य मायाविलासम् नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोष अवबोधे विधिर्वा व्यासेधो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः क्षुत्तृष्णलोपमात्रे सततकृतधियो जन्तवः सन्ति अनन्ताः तेभ्यो विज्ञानवत्वात् पुरुषैः वरः तज्जनिः दुर्लभैव तत्रापि आत्मा आत्मनः स्यात् सुहृदपि च रिपुः यः त्वयि न्यस्तचेताः ताप उच्छित्तेः उपायं स्मरति सह सुहृत् स्वात्म वैरी ततो अन्यः त्वत्कारुण्ये प्रवृत्ते क इव न हि गुरु लोकवृत्तेऽपि भूमा सर्वक्रान्तापि भूमिः न हि चलति ततः तत्क्षमां शिक्षयेयं गृह्णीयाम् ईश तत् विषयपरिचये अपि अप्रसक्तिं समीरात् व्याप्तत्वं च आत्मनो मे गगनगुरुवशात् पातु निर्लेपता च स्वच्छस्यां पावनो अहं मधुर उदकवत् वह्निवत् मा स्म गृह्णां सर्वम् अन्नीनः अपि दोषं तरुषु तम् इव मां सर्वभूतेषु अवेयां पुष्टिः नष्टिः कलानां शशिन इव तनोः न आत्मनो अस्ति इति विद्यां तोयादि व्यस्तमार्ताण्डवत् अपि च तनुषु एकतां त्वत्प्रसादात् स्नेहात् व्याध आत्तपुत्र प्रणयमृत कपोतायितो मा स्म भुवं प्राप्तं प्रश्न सहेय क्षुतमपि शयुवत् सिन्धुवत् स्याम् अगाधः मापप्तं योषिदातौ शिखिनि शलभवत् भृङ्गवत् सारभागे भूयासं किन्तु तद्वत् धनचयनवशात् माहम् ईशप्रणेशम् मा बध्यासं तरुण्या गजैव वशया न आर्जेयं दनौघं हर्ता अन्यः तं हि माध्वीहर इव मृगवति मामुहं ग्राम्यगीतैः न अति आसञ्चेय भोज्ये जश इव बडिशे पिङ्गलावत् निराशः सुभ्यां भर्तव्ययोगात् कुरर इव विभो सामिषः अन्यैः हनन्यैः वर्तेय त्यक्तमानः सुखम् अतिशिशुवत् निस्सहायः चरेयं कन्याया एकशेषो बलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो न अवबुद्ध्यै परम् इषुकृत् इव क्ष्माभृत् आयानघोषं गेहेषु अन्यप्रणीतेषु अहि इव निवसानि उन्दुरोः मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगत् इति
ऊर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विद्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं दत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं त्यज पवनपुराधीश यत् प्रेमहेतोः गेहे विद्धि कळत्रादिषु च विविशिताः त्वत्पदं विस्मरन्ते सोऽयं वह्नेः शृणो वा परमिह परतः साम्प्रतं च अक्षिकर्ण त्वच्चिह्वाद्या विकर्षन्ति अवशमतैतः को अपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनः अधुना तर्हि निःशेषरोगा हृत्वा भक्तिं दृढिष्टां कुरु तव पद पङ्केरुहे पङ्कजाक्ष नूनं नानाभवन्ते समधिगतम् अमुं मुक्तिदं विप्रदेहं क्षुद्रे हा हन्त मामा क्षिप विषयरसे पाहि मां मारुतेश 94th दशकं शुद्धा निष्कामधर्मेः प्रवर गुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यपगतम् अखिल व्याप्तम् आवेदयन्ते नानात्वा स्थौल्य कार्ष्यादितु गुणजवपुः सङ्कतो अध्यासितं ते वह्नेः दारुप्रभेदेषु इव महत् अणुता दीप्तता शान्तदादी आचार्य आख्य अधरस्थ अरणि समुनमिलत् शिष्यरूप उत्तररणे आवेदः उद्भासितेन स्फुटतरपरिबोध अग्निना दह्यमाने कर्मालीवासना तत्कृतशतनुभुवन भ्रान्ति कान्तारपूरे दाह्य अभावेन विद्या शिखिनि च विरते त्वन्मयी खलु अवस्था एवं त्वत्प्राप्तितो अन्यो न हि खलु निखिल क्लेशहानेरुपायः न एकान्त अत्यन्तिकाः ते कृषिवत् अगत षड्गुण्य षट्कर्मयोगाः दुर्वैकल्यैः अकल्या अपि निगमपथाः तत्फलानि अपि अवाप्ता मत्ताः त्वां विस्मरन्तः प्रसजति पतने यान्ति अनन्तान् विषादान् त्वत्लोकात् अनन्यलोकः क्वनु भयरहितो यत् परार्धद्वय अन्ते त्वद्भीतः सत्यलोके अपि न सुखवसतिः पद्मभूः पद्मनाभ एवं भावेतु अधर्म अर्जित बहुतमसां का कथा नारकाणां तन्मे त्वं चिन्ति बन्धं वरद कृपणबन्धो कृपापूरसिन्धो याथार्थ्यात् त्वन्मयस्य एव हि मम न विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवत्
विमुक्तिं गतवती च भिता तावती तावतेको भुङ्क्ते देहद्रुमस्थो विषयफलरसात् न अपरो निर्व्यय आत्मा जीवन्मुक्तत्वम् एवं विधम् इति वचसा किं फलं दूरदूरे त्वन्नाम अशुद्धबुद्धेः न च लघुमनसः शोधनं भक्तितो अल्यते तन्मे विष्णो कृषिष्ठाः त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यामुक्षु किञ्चित् गुरुवचनमिलत् त्वत्प्रबोधः त्वत् आत्मा शब्दब्रह्मणि अपीह प्रयतति मनसः त्वां न जानन्ति केचित् कष्टं वन्द्यश्रमाः ते चिरतरम् इह गां बिभ्रते निष्प्रसूतिं यस्यां विश्व अभिरामः सकलमलहरा दिव्यलीलावताराः सच्चित् सान्त्रं च रूपं तव न निगदितं तां न वाचं भ्रियासम् यो यावन् यादृशो वा त्वम् इति किमपि न एव अवगच्छामि भूमा एवं च अनन्यभावः त्वत् अनुभजनम् एव आद्रिये चैद्यवैरे त्वत् लिङ्गानां त्वत् अङ्घ्रि प्रियजनसदसां दर्शन स्पर्शनादेः भूयान्मे त्वत्प्रभोजान् अतिनुति गुणकर्मानुकीर्तिः आदरो अपि यद्यद् लभ्येत तत्तत्त्व समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेह उन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव सूर्य अग्नि ब्राह्मण आत्मादिषु लसित चतुर्बाहुम् आराधये त्वां त्वत्प्रेम आद्वत्तरूपो मम सततम् अभिष्यन्ततां भक्तियोगः ऐक्यं ते दानहोम व्रतनियमतपः साङ्ख्ययोगैः दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुः आनन्दसान्द्रं भक्तेषु अन्येषु भूयः सु अपि बहुमनषे भक्तिमेव त्वम् आसां तन्मे त्वद्भक्तिमेव दृढय हरगतान् कृष्णवातालयेश।